जय श्री कुल देवता। शास्त्र कहते हैं कि नरक चतुर्दशी के दिन यमराज स्तोत्र सुनने से आपके जन्मों जन्मों के पाप दोष नष्ट हो जाते हैं। परिवार पर आया अकाल मृत्यु का भय सदा के लिए समाप्त हो जाता है और आपको सीधे नरक की घोर यातनाओं से मुक्ति मिलती है। नरक चतुर्दशी पर यह यमराज स्तोत्र के 11 पाठ आपके घर और परिवार को यमदूतों के पाश से बचाकर आरोग्य और दीर्घायु प्रदान करते हैं। तो आइए पूरी श्रद्धा और भक्ति के साथ इस दिव्य श्री यमराज स्तोत्रम का पाठ सुने और यमदेव से अपने लिए तथा अपने परिवार के लिए सुरक्षा और मोक्ष का वरदान मांगे। श्री यमराज स्तोत्रम। धर्मराज नमस्तुभ्यं मृत्युंजय नमोस्तुते। अकाल मृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयंकरः। तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तुते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युंजय नमोऽस्तु ते। अकाल मृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयंकरः। तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युंजय नमोऽस्तु ते।
अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते। अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते। अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः।
आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते अकालमृत्युहरं देवं पापनाशकं नमामि तं त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः त्वयि प्रीते महादेव नरा न दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते दीपं दानेन देवेश सुखसौभाग्यदायकः आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते अकालमृत्युहरं देवं पापनाशकं नमामि तं त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः त्वयि प्रीते महादेव नरा न दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते दीपं दानेन देवेश सुखसौभाग्यदायकः आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते अकालमृत्युहरं देवं पापनाशकं नमामि तं त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते यमाय धर्मराजाय मृत्यवे चान्तकाय च
वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते। अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः। तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते। अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः। तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरान् दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन्
न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। धर्मराज नमस्तुभ्यं मृत्युञ्जय नमोऽस्तु ते। अकालमृत्युहरं देवं पापनाशकं नमामि तं। त्वं वैवस्वतः कालः सर्वभूतशयङ्करः तैलरूपेण पूज्योऽसि दण्डपाणिर्नमोऽस्तु ते। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतशयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः। पापभीतिं हर त्वं मे दुष्टजन्मनिवर्तकः। त्वयि प्रीते महादेव नरा न दुर्गतिं व्रजेत्। दीपं ददामि ते नित्यं यमराज नमोऽस्तु ते। दीपं दानेन देवेश सुखसौभाग्यदायकः। आरोग्यं च चिरञ्जीवित्वं भयविहीनं पदं देहि। धर्मकर्म परो भूयां त्वत्कृपां मे सदास्तु। त्वम् आदिः त्वम् अनादिः च त्वं हि पाशासि सर्वतः। त्वम् अनाश्रित्य लोकेऽस्मिन् न गतिं विन्दते नरः। यं स्तोत्रं पठते नित्यं चतुर्दश्यां विशेषतः तस्य नश्यति पापानि यमलोकात् समोक्तयेत्। श्रीयमराजस्तोत्रम् श्रीयमदेवार्पणमस्तु।